श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् दशमः सर्गः सुमन्त्रादीन् रामाभिषेक सामग्री सम्पादने नियोज्य यावत् प्रियाख्यायको दशरथः कैकेयी गृहमुपयाति तावतां तत्रादृष्टा प्रतीहारीं पप्रच्छ तया च क्रोधागारशयने सुप्तेत्यावेदित तत्प्राप्योत्ताप्य कैकेयी मुपलालन पूर्वकं समाश्वासयत् विदर्शिता यदा देवी कुब्जया पापया भृशं तदा शेते स्म सा भूमौ दिग्धविद्धेव किन्नरी निश्चित्य मनसा कृत्यं सा सम्यगिति भामिनी मन्तरायै शनै सर्वम् आचचक्षे विचक्षणा दीना निश्चयं कृत्वा मन्तरा वाक्यमोहिता नागकन्येव निश्वस्य धीकमुन्नं च भामिनी मुहूर्तं चिन्तयामास मार्गमात्मकु सुखावहं सा सुहृच्छार्थकामा च तं निशम्य विनिश्चयम् बभूव परमप्रीता सिद्धिं प्राप्येव मन्तरा अथ सा रुषिता देवी सम्यक् कृत्वा विनिश्चयम् संविवेशावला भूमौ निवेश्य भ्रकुटिं मुखे ततश्चित्राणि माल्यानि दिव्यान्याभरणानि च अपाविद्धानि कैकेया तानि भूमिं प्रपेदिरे तया तान्यपविद्धानि माल्यान्याभरणानि च अशोभयन्त वसुधां नक्षत्राणि यथा नभः क्रोधाघारे च पतिता सा बभौ मालिनाम्बरा एकवेणीं दृढां बद्ध्वा गतसत्त्वेव किन्नरी आज्ञाप्य तु महाराजो राघवस्याभिषेचनम् उपस्थानमनुज्ञाप्य प्रविवेशनिवेशनम् अद्य रामभिषेको वै प्रसिद्ध इति जज्ञिवान् प्रियार्हां प्रियमाख्यातुं विवेशान्तःपुरं वशी सकैकेय्या गृहं श्रेष्ठं प्रविवेशमहायशाः पाण्डुराभ्रमिवाकाशं राहुयुक्तं निशाकरः शुकबर्ही समायुक्तं क्रौञ्चहंसरुतायुतं वादित्ररवसङ्गुष्टं कुब्जा वामनिकायुतं वामनिकायुतं लतागृहैश्चित्रगृहैः चम्पकाशोकशोभितैः दान्तराजतसौवर्णा वेदिकाभिः समायुतं नित्यपुष्पफलैर्वृक्षैर्वापीभिर् वापीभिरुपशोभितं दान्तराजतसौवर्णैः संवृतं परमासनैः विविधैरन्नपानैश्च भक्ष्यैश्च विविधैरपि उपपन्नं महार्हैश्च भूषणैस्त्रिदिवोपमं सप्रवेश्य महाराजस्व स्वमन्तःपुरमुद्मृद्धितं मृद्धिमत् सप्रवेश्य महाराजस्वमन्तःपुरमृद्धिमत् न ददर्श स्त्रियं राजा कैकेयीं शयनोत्तमे सकामबलसंयुक्तो रत्यर्थी मनुजाधिपः अपश्यन्त दयितां भार्यां पप्रच्छ विषसाद च नहि तस्य पुरा देवी तां वेलामत्यवर्तत न च राजा गृहं शून्यं प्रविवेश कदाचन ततो गृहगतो राजा कैकेयीं पर्यपृच्छत यथा पुरमविज्ञाय स्वार्थालिप्सुमपाण्डितां यथा पुरमविज्ञाय
स्वार्थालिप्सु पण्डितां प्रतिहारी स्वथोवाच संस्रस्था तु कृताञ्जलिः देवदेवी भृशं क्रुद्धा क्रोधागारम अभिद्रुतां प्रतिहार्या वच श्रुत्वा राजा परम दुर्मनाः विषसाद पुनर्भूयो लुलितव्याकुलेन्द्रियः तत्र तां पतितां भूमौ शयानाम तथोचिताम् प्रतप्त इव दुःखेन सोपश्यज्जगदीपतिः जगतीपतिः सवृद्धस्तरुणीं भार्यां प्राणेभ्योऽपि गरीयसीम् अपापः पापसङ्कल्पां ददर्श धरणीतले लतामिव विनिष्कृतां पतितां देवतामिव किन्नरीमिव निर्धूतां च्युतामप्सरसं तथा यथा मायामिव परिभ्रष्टां हरिणीमिव संयताम् करेणुमिव दिग्धेन विद्धां मृगयुनावने महाराज इवारण्ये स्नेहात् परम दुःखितां परिमृज्य च पाणिभ्याम् अभिसंसृतचेतनः कामी कमलपत्राक्षी मुवाच वनितामिदं नते अहमभिज्ञा जानामि क्रोधमात्मनि संश्रितं देवी केनाभियुक्तासि केन वासि विमानिनां विमानिता देवी केनाभियुक्तासि केन वासि विमानिता यदि तं मम दुःखाय शेषे कल्याणि पांसुषु भूमौ शेषे किमर्थं त्वं मयि कल्याणचेतसि भूतोपहत चित्तेव मम चित्त प्रमाथिनि सन्ति मे कुशला वैद्यास्त्वभि तुष्टाश्च सर्वशः सुखितां त्वां करिष्यन्ति व्याधिमाचक्ष्व भामिनि कस्य वापि प्रियं कार्यं केन वा विप्रियं कृतं कः प्रियं लभतामद्य को वा श्रुमहत् आप्रियं मारौत्सीर्माच्छकाशित्स्वं देवी संपरिशोषणम् अवध्यो वध्यतां को वा वध्यः को वा विमुच्यतां दरिद्रः को भवेदाढ्या द्रव्यवान् वाप्य किञ्चनः अहं च हि महीयाश्च सर्वे तव वशानुगाः न ते कञ्चिदभिप्रायं व्याहन्तुमह अहमुत्सहे आत्मनो जीवितेनापि ब्रूहि यन्मनसि स्थितं बलमात्मनि जानन्ति न मां शङ्कितुमर्हसि करिष्यामि तव प्रीतिं सुकृतेनापि ते शपे यावदा वर्तते चक्रं तावतीमेव सुन्दरा द्राविडा सिन्धुसौवीरा सौराष्ट्रा दक्षिणापथाः वङ्गाङ्गमगधा मत्स्या समृद्धा काशिकोसलाः तत्र जातं बहुद्रव्यं धनधान्यमजाविकम् ततो वृणीष्व कैकेयी यद्यत्वं मनसेच्छसि किमायासेन ते भीरु उत्तिष्ठोत्तिष्ठ शोभने तत्त्वं मे ब्रूहि कैकेयी यतस्ते भयमागतं तत्ते व्यपनयिष्यामि निहारमिव रश्मिवान् ततोक्ता सा समाश्वस्ता वक्तुकामा तदप्रियं परिपीडयितुं भूयो भर्तारमुपचक्रमे इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे दशमः सर्गः।